अङ्गं हरेः पुलकभूषणमाश्रयन्ती भृङ्गागनेव मुकुलाभरणं तमालम् अङ्गीकृता किल विभूतिरपाङ्गलीला माङ्गल्यतास्तु मम मङ्गलदेवताया मुग्धा मुहुर्विधदतने मुरारे प्रेमत्र पाप्रणिहितानि कथागतानि माला दृस्सहोर्म सा मे श्रियं दिशतु सागरसम्भवाय विश्वामरेन्द्रपदविभ्रमदानदक्षम् आनन्दहेतुमधिकं मुरविद्विषोऽपि मयि मईक्षणमीक्षणार्थम् इन्दीवरोदरसहोदरमिन्दिराय आ मीलिताक्षिमधिगम्य मुकुन्द आनन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थितकनिकपक्षनेत्रं भूते भवन्मेयमहभुजङ्गशयाग्नया कालामुद्दालि ललितोरसिकैटभारे धाराधरे स्मरति यतटिधङ्गने वा मातु स्मस्तजगता महनीयमूर्ति भद्राणि मे दिशतु भार्गवनन्दनाय बाह्वन्तरे मधुजितश्रितकौस्तुभेया हारावणीव हरिनीलमयी विभाति कामप्रधा भगवतोऽपि कटाक्षमाला कल्याणमाहतु मे कमला प्राप्तं पदं प्रथमत खलु यत्प्रभावात् माङ्गल्यबाजिमधुमादनि मन्मथेन मय्यापतेतदिह मन्दरमीक्षणार्थं मन्दारसं च मकरालय कन्यकाया दद्यादयानुपवनो द्रविणाम्बुधाराम् अस्मिन्न किञ्चन विहङ्गसि विहङ्गसिसौ विषण्णे दद्यादयानुपवनो द्रविणाम्बुधाराम् अस्मिन्न किञ्चन विहङ्गसि विहङ्गशिशो विषण्णे दुष्कर्मघर्ममपनीयचिराय दूरम् नारायणप्रणयिनिनय नामुवाहा इष्टाविशिष्टमतयोऽपि यया दयार्द्रदृष्ट्या त्रिविष्टपपदं सुलभं लभन्ते दृष्टिप्रवृष्टि मम दीप्तिरिष्टां पुष्टिं कृष्टि मम पुष्करविष्टराय गीर्ड

నా పేరు కొడవటి గంటి వాణి